शृण्वन्नो दिवसे ददातनो हे नाम वित्रयमदो मया भक्तमगाधूनां पापेभ्यश्च प्रतिग्रहः इन्द्रो वरुणो बृहस्पतिश्च विदातवनन्तपुनः पुनः क्रूरं यदमेभ्यो यदशान्तं तदवगच्छत वरुणो राजा पाणिना ह्यवमर्षदो नागस्य पृष्ठमानस्य गच्छे ब्रह्मलोकदा ब्रह्मे गङ्गे यमुने सरस्वती सुजत्रस्तोमगोदजदावर्षया अहमस्मि ब्रह्माहमस्मि कार्यवगीर्णेस्तेनो भ्रूणः गुरुधल्वगः भूमिस्वमागो रोदयस्व प्रवदन्ति धीरा पवित्रे अधियानो अव्ये बृहत्सोमो वावृधे सुभान इन्दु महेरणाय दक्षसे मादरः अग्निं यागर्भं दधिरे विरूपास्तानाभश्यग्रस्य न भवन्तु भगास्तानाभश्यग्रस्य न भवन्तु पृथिवीं वयसोन्दन्ति शुक्रास्तानः पश्यग्रस्य न भवन्तु सर्वागो अग्निरोरप्सुषदो हुवे भोर्मयमर्त्यो बलमोदो निधत्तानस्वभर्जनः पवित्रे धविदर्शे
अश्वायवः पवित्रेण पुनाहिमा अग्ने दक्षै पुनाहिमा देवापो दिव्यङ्गजः ब्रह्म पुनीमहे समृद्धगोहितम्